शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वागीशासुमनसः सर्वार्थानुपक्रमे यं नत्वा कृतकृत्या स्युत् तं नमामि गजाननम् श्रीसरस्वती प्रार्थना दोभिर्युक्तचतुर्भिः स्फटिकमणिमयि मक्षमाला दधाना हस्तेनैकेन पद्मं स्थितमपि च शुक्रं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना या सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना श्रीवाल्मीकिस्तुतिः कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति पराङ्गतिम् यः पिबन्ति सततं रामचरितामृतसागरम् अतृप्तस्थं मुनिं वन्दे प्राचेतसमकल्मषम् श्री हनुमत्स्तुतिः अंजनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयमदिपाटलाननं काञ्चनात्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं पावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमद राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वदात्मजं वानरयुद्धमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीरामध्यानं वेदवेद्ये पुरे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना वैदेही सहितं सूरतरुमतले हैमे महामाण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रपञ्च न सुते तत्त्वं मुनिपयः परम् व्याख्यान्तं भारतातिपिः परिवृतं रामं भजे श्यामलम्।
बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं भूत्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो घूटजत्रुररिन्तमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्ताङ्कः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्तश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् प्रजापति समश्रीमान् दातारि भुनिसूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता द्रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेद वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः सर्वदा बिहद्दः सद्भिः समुद्र इव सिन्धुभिः आर्य सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये दैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशक्रोधे क्षमया प्रतिविशमः धनदेन संस्यागे सत्ये धर्मैवा परः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसीतं प्रकृतीनां हितैर्युक्तं प्रहृति प्रियकाम्यया यौवराज्येन संयुक्तुम् ऐच्छत् प्रीत्या महीपतिः दस्याभिषेकसंभारान् दृष्ट्वा भार्यात कैकेयी पूर्वं दत्तवरा देवी वरमेण मया शत विवासनं सरामस्य हरदस्याभिषेचनं ससत्यवचनात् राजा धर्मभाषेण संयतः विवासयामासासीतं रामं दशरथः प्रियं स जगामावनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताव्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च
शृङ्गिवेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया ते वनेन वनं गत्वा नदी स्थित्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसदं कृत्वा रममाना वनेत्रयः देवगन्धर्वसङ्गासः तत्र ते नियवसन् सुखं चित्रकूटं गदे रामे पुत्रशोकदुरस्तता राजा दशरथस्वर्गं जगाम विलपन् सुतं मृते तस्मिन् भरतो वसिष्ठप्रमुखैर्विजयैः युज्यमानो राज्याय नैचत् राज्यं महाबलः सजा कामवनं वीरो रामपादप्रसादः गत्वा तु सुमहात्मानं रामं सत्यपराक्रमम् अयचात् प्रादारं रामम् आर्यभावः पुरस्कृतः तमेव राजा धर्मज्ञ इति रामं वसोब्रवीत् रामोऽपि परमोदारः सुमहायसः ओके न चैचत्पितुरातेषात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं तत्त्वा पुनः पुनः निवर्तयामास ततो भरदाग्रजः सकाममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामो गरोत्राज्यं राम गमनकाङ्क्षया कथेतु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेगाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विरातं राक्षसं हत्वा सरभङ्गं ददर्शः सुदीक्ष्णं साप्यगत्स्यञ्च अगस्त्यभ्रातरं तथा अगस्त्यवचनात् चैव जक्राहैन्तरं शरासनम् गत्कंस परमप्रीतः तूणे साक्षयसायकौ वसस्तस्य रामस्य वने वनचरैः सह ऋषयोऽप्यागमन् सर्वे वदया सुररक्षसां स तेषां प्रतिशुश्राव राक्षसाणां तथा वने प्रतिज्ञातश्च रामेण वदः सय्यदि रक्षसां ऋषीणाम् अग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यादुद्युक्तान् सर्वराक्षसान् करं कृषिरसं चैव दूषणं सैव राक्षसम् निजगानरणे रामस्तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनाम् रक्षसामिह धान्यास्यं सहस्राणि चतुर्दश ततो ज्ञातिवदं श्रुत्वा रावणस्क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमानः सुबहुशो मारीचेन स रावणः
न वीरो बलवता क्षमो रावणदेहते अनादृत्य तु दद्वाक्यं रावणकालचोदितः जगासगमाति च तस्य श्रमपदं तेन मायाविना दूरम् अभाव्य नृपाच्च जगामपारिणामस्य गृत्रं हत्वा जडायुषं गृत्रं च निहतं दृष्ट्वा श्रुत्वा च मैथिली राघवशोऽपि संदग्धो विलयाकुलेन्द्रियः ततस्तेनैव शोकेन गृत्रं च दत्त्वा जडायुषम् मार्गमानोयने सीता राक्षसन्ददर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनं तं निहत्यं महाबाहु दक्षः स्वर्गतश्च सः सश्चास्य कथयामास शबरी धर्मचारिणीं श्रमणां धर्मनिपुणां विगच्छति राघवं सोऽभ्यगच्छन् महातेजा शबरीं शत्रुसूदनः शबर्या पूजितैः सम्यग्रामो दशरथात्मजः पम्पातीरे हनुमतः संगतो वानरेणः हनुमद्वचना चैव सुग्रीवेन समागतः सुग्रीवाय च तत्सर्वं शङ्खद्रामो महाबलः आदित्तस्तदगथावतं सीतायाश्च विशेषतः सुग्रीवश्वापि तत्सर्व श्रुत्वा रामस्य वानरः चकार शङ्खमरामेण प्रीतश्चैवाग्निसाक्षिकं ततो वानरराजेन वैशुनकथनं प्रति रामाय वेदितं सर्वं प्रणया दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवदं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवशङ्कितश्चासीत् नित्यं वीर्येण राघवे राघवप्रत्ययार्थं तु दुन्दुभेः कार्यमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः पादाङ्कुष्ठेन चिक्षेप सम्पूर्णं दशयोजनम् बिभेद च पुनस्तालान् सप्तैकेन मघेक्षिणा गिरिं सरसातलं चैवं जनयन् प्रत्ययं तदा ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः किष्किन्धां रामसहितो जगाम च गुहां तदा ततो गच्छत्तरित्वरः सुग्रीवो हेमपिङ्गलः तेन नातेन महता निर्जगाम हरीश्वरः अनुमान्य तथा वारां सुग्रीवेण समाकबः निजगानस तत्रैनं
सरेणैकेन राघवः ततः सुग्रीववशनात् हत्वा वालिनमाघवे सुग्रीवमेव तत् राज्ये राघवः पादयत् ततः सर्वान् समानीय वानरर्षभः दिशः प्रस्थापयामास जनकात्मजां ततो कृत्लस्य वसनात् संवादे हनुमान् बली शतयोजनविस्तीर्णं पुब्लुवे लवणार्णवम् तत्र लङ्कां समासाद्य पुरीं रावणपालितां ततश्च सीतां ध्यायन्तीम् अशोकवनिकां कथां निवेदयित्वाभिज्ञानं प्रवृत्तिं विनिवेद्य च समाश्वास्यश्च वैदेहीं मर्दयामास तोरणम् पञ्चसेनाग्रहान् हत्वा सप्तमन्त्रिसुतानपि शूरमक्षं च निष्पिष्य ग्रहणं समुपागमत् अत्रेणोन्मुक्तमात्मानं ज्ञात्वा पैतामहात्परात् मर्शयन् राक्षसान् वीरो यन्त्रिणस्तान्यदृच्छया ततो दत्त्वा पुरीं लङ्कां मृते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान्महाकपिः कोऽपि गम्य महात्मानं धृत्वा रामं प्रदक्षिणं न वेदयदमेयात्मा दृष्टा सीतेति ततः सुग्रीवसहितः गत्वा तीरं महासमुद्रे समुद्रं चोपयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रः सरितां पतिः समुद्रवचनाच्चैव नलं सेतुमहारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाघवे रामः सीतामनुप्राप्य परां व्रीडामुपागमत् तामुवाच ततो रामः पुरुषं जनसंसति अमृष्यमाना सा सीता विवेशज्वलनं सति ततोऽग्निवचनात् सीता ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रकृष्टः पूजितः सर्वदेवतैः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः अभिषिच्य सलङ्घायां राक्षसेन्द्रं विभीषणं कृतकृतश्च तथा रामः विज्वर प्रमुमोतः देवदाभ्यो वरं प्राप्य समुत्थाप्य च वानरात् अयोध्यां प्रस्थितो रामः पुष्पकेन सुहृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् सुग्रीवसहितस्तदा पुष्पगं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जडां हित्वा भ्रातृभिः सहितो नखः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् भ्रगृष्टो मुदितो लोकः दुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोहश्च दुर्भिक्षभयवर्जितः न पुत्रमरणं किञ्चित्
त्रक्ष्यन्ति पुरुषा क्वचित् नार्यश्च विधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं वयं किञ्चित् नाप्सु मञ्चन्ति जन्तवः न वादचं वयं किञ्चित् नाभिज्वरकृतं तथा न चाभिक्षुद्वयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिता सर्वे यथा कृतयुगो युगे तथा अश्वमेधः सदैरिष्ट्वा तथा बहु सुवर्णकैः गवां कोट्ययुतं दत्त्वा ब्रह्मलोकं प्रयास्यति असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशान् शतगुणान् प्रापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियुक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासीत्वा ब्रह्मलोकं गमिष्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्रपौत्रः सगनः प्रेत्यस्वर्ध्ये महीयते पठन् द्विजो वा कृशपवत्वमीयात् शाशक्रियो भूमिपतित्वमीयात् वनिज्जनपन्यफलत्वमीयात् जनस्य शूद्रोऽपि महत्वमीयात् इत्याश्रे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये श्रीमद्बालकाण्डे श्रीरामायणकथा संक्षेपो नाम प्रथमसर्गः समाप्तम्। अथ एकश्लोकी सुन्दरकाण्डम् यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाभिः कपिभिर्युतो रामचन्द्रं भजे इति एकश्लोकी सुन्दरकाण्डं समाप्तम्। हरिः ओम्। மங்களம். நைவேத்தியம் பண்ணிடலாம் இல்லையா? ஆர்த்தி எடுக்கலையா? ஆர்த்திக்கு அப்புறமா நைவேத்தியம். நைவேத்தியம் பண்ணிட்டு ஆர்த்தி. రామానినో నమ్మితి రామానినో నమ్మితి మహదుడను అసయల్దగనే సాకేతనగవాడుడౌ సాకేతనగవాడుడౌ వరదరాజశ్రీవద వాడినోద వరదరాజశ్రీని వసనాదర జనాయక వసనాదర జనాయక రామా
किं परादय रामाने नौगीते रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलम् कोसलेशाय मन्दहासदासपोषणाय वासवादिविनुतसद्वराजमङ्गलम् चारुकुङ्कुमोपेतचन्दनादिचर्चिताय हारकटकशोभिताय भूरिमङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलदसदृश देहाय चारुमङ्गलम् देवकी सुपुत्राय देवदेवोत्तमाय भावजा गुरुवराय भव्यमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्राननाय अण्डजातवाहनाय अतुलमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुमुखचित्तकामिताय शुभ्रमङ्गलम् रामदासाय मृदुलहृदयकमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् स्वामी भद्रगिरिवराय सर्वमङ्गलम् स्वामी भद्रगिरिवराय सर्वमङ्गलम् मङ्गलं मङ्गलं कौसलेन्द्राय महनीय गुणाब्धये चक्रवर्ती तनूजाय सर्वभौमात्मङ्गलम् अमृतोन्पादने दैत्यं नतो व्रजधरस्य यत् अदिति मङ्गलं प्राधात् तत्ते भवतु मङ्गलं त्रीन् विक्रमान् प्रगमतो विष्णोर्मिततेजस यदासीन्मङ्गलं राम तत्ते भवतु मङ्गलं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। लोकाः समस्ता सुखिनो भवन्तु लोकाः समस्ता सुखिनो भवन्तु लोकाः समस्ता सुखिनो भवन्तु।